नमस्कारः। संस्कृत ज्ञानसागरे दर्शकस्नेहस्य नौदण्डमादाय निर्बाधम् अग्रेसरन्ती इयं वार्तावली पुनः उपस्थितास्ति भवतां समेषां मनोविनोदनाय। तां च आदाय उपस्थितोऽस्मि अहं सञ्जयः। अहं चास्मि ऋचा। संस्कृतस्य ज्ञानोदधौ अस्मिन् नानाविध महार्घरत्नानि विद्यन्ते। तेषु चैव बोधप्रदसुभाषितानाम् अस्ति अतिविशिष्टस्थानम्। को हि बोधो वर्तते अद्यतने सुभाषिते इति जानीमः। अग्रेभ्यो ग्रन्थिनः श्रेष्ठाः ग्रन्थेभ्यो धारिणो वराः धारेभ्यो ज्ञानिनः श्रेष्ठाः ज्ञानेभ्यो व्यवसायिनः। निरक्षर लोगों से ग्रंथ पढ़ने वाले श्रेष्ठ होते हैं, उनसे भी अधिक ग्रंथ समझने वाले श्रेष्ठ होते हैं। ग्रंथ समझने वालों से भी अधिक आत्मज्ञानी श्रेष्ठ होते हैं तथा उनसे भी अधिक ग्रंथ से प्राप्त ज्ञान को उपयोग में लाने वाले श्रेष्ठ होते हैं। Those who can read the texts are better than the unlettered. Even better are those who can understand what they read. Better still are those who have internalized what they understood, while best are those who put their knowledge into practice. विद्या अध्ययनमेव अवलम्ब्य सम्प्रति देशदेशान्तरगमनमपि सुगमं सिद्ध्यति। वसुधैव कुटुम्बकं चेति उक्तिं च सत्यापयति। अतश्चैव नानाविध वार्तानाम् अवगमनम् आवश्यकं। तदर्थं चैव कल्पन्ते प्रवाहि वार्ताः। प्रधानमन्त्रिणा नरेन्द्र मोदिना भणितं यत् दक्षिणाफ्रीका देशः महात्मा गान्धिनः कर्मभूमिः, नेल्सन् मण्डेला वर्यस्य च जन्मभूमिः अस्ति। तेन उदीरितं यत् भारतं हि आशाभूमिः, या हि समरसता आशावादिता क्षमतोर्जसां स्थलीरूपेण परिज्ञेया। भारत दक्षिणाफ्रीका देशाभ्यां सन्धि चतुष्कं हस्ताक्षरितम्। मोजाम्बिक यात्रा समाप्तेः प्राक् प्रधानमन्त्री नरेन्द्र मोदी मोजाम्बिक राष्ट्रपतिना सह विविध विषयेषु परिचर्चां व्यदधात्। आतंकवादम् अतिभीषण संकटत्वेन प्रतिपाद्य देशद्वयेन सामुद्रिक सुरक्षा सहितेषु सकल विषयेषु सहयोगवर्धनाय सहमतिः विहिता। बांग्लादेश राजधान्यां ढाका नगर्याम् अन्यतम खाद्यालये धर्मदुराग्रहिभिः दुरासादित विस्फोटानन्तरं टीकापात्रतां गतं मुस्लिम धर्मगुरुं जाकिर नाइकं विरुध्य अन्वीक्षणम् आदिष्टम्। मुम्बै आरक्षिबलेन अन्वीक्षणम् अङ्गीकृतम्। गृहमन्त्रिणा भणितं यत् आतंकवाद समर्थकः कश्चिदपि प्रयासः नैव सहिष्यते। अमेरिकायां डलासनगरे पञ्चारक्षिणां व्याघातकः भुशुण्डीधारकः अभिज्ञातः। आक्रामकस्य गृहात् विस्फोटास्त्रसामग्री अधिगता। आरोपी एषः प्राक्तनसैनिकः वर्तते। जुलाई मासे सप्तमतिथितः तीर्थक्षेत्रे पुरीनगर्यां रथयात्रोत्सवः समारब्धः। श्रद्धालुभिः भगवतां बलभद्र सुभद्रा जगन्नाथानां दर्शनपुण्यम् अधिगतम्। आकाशवाण्यां रथयात्रोत्सवस्य साक्षात् विवरणं संस्कृतभाषया प्रसारितम्। पुरी नगरीय रथयात्राम् अधिकृत्य वालुकाशिल्पिना सुदर्शनेन एकदिनावधौ 3,100 शिल्पानि विरच्य लिम्का बुक ऑफ रिकॉर्ड्स इति कीर्तिमान सञ्चयी स्थले स्वीय कीर्तिमानं स्थापितम्। मानव संसाधन विकास मन्त्रालयेन पोषितां सन्धि परियोजनाम् अनुसृत्य खडगपुर स्थितेन भारतीय प्रौद्योगिकी संस्थानेन भाषा विकासाय प्रयतिष्यते। प्राचीन ग्रन्थेषु निहितस्य विज्ञान सम्बन्धी ज्ञानस्य प्रकाशनमस्ति अस्य उद्देश्यः। यूरो चषक स्पर्धायाः अन्त्यद्वन्द्वाय सङ्घौ निश्चितौ। आतिथेयः फ्रांस देशः पुर्तगाल देशेन सह स्पर्धिष्यते। नवदिल्ल्यां साहित्याकादमी श्री लाल बहादुर शास्त्री राष्ट्रीय संस्कृत विद्यापीठस्थ महिलाध्ययन केन्द्राभ्यां संयुक्त रूपेण संस्कृत विदुष्याः क्षमादेवी राव पंडितायाः 26,100तमीं जयन्तीम् आलक्ष्य परिसंवादास्मिता चेत्याख्य कार्यक्रमः समायोजितः। संजय, अपि जानासि
जीवने यशोधिगमाय मनसि दृढसङ्कल्पशक्तिः अपरिहार्या, तदा तु विघ्नानि अपि दूरतः एव पलायन्ते। जाने जाने विघ्नैः पुनः पुनरपि प्रतिहन्यमानाः प्रारब्धचोत्तमजनाः न परित्यजन्ति। इयमेव उक्तिः सार्थकताम् आपादिता अस्ति अद्यतन विशेषातिथिना। डॉक्टर दयाल सिंह पवारः दृष्टिदोषोपहतेन अपि अमुना सङ्कल्पशक्तिम् अधिरूह्य भाषाविज्ञानक्षेत्रे अनुपमं शोधकार्यम् अनुष्ठितमस्ति। व्यक्तित्व परिष्कारे अंगबाधा शरीरबाधा वा न केनापि प्रकारेण समस्याम् उत्पादयति। अस्य प्रमाणत्वेन अद्य अस्माकं पुरतः अस्ति श्री लाल बहादुर शास्त्री राष्ट्रीय संस्कृत विद्यापीठे व्याकरण विभागे सहायकाचार्यः डॉक्टर दयाल सिंह पवारः। विविधेषु विकलांगता संबद्धेषु सामाजिक संगठनेषु विविधानि दायित्वानि निर्वहति भवान्। सममेव च अखिल भारतीय समदृष्टि क्षमता विकास अनुसंधान मंडले राष्ट्रीय अध्यक्ष पदे विराजते भवान्। भवतः जीवनं तु दिव्यांग जन सेवायै संस्कृत सेवायै चैव समर्पितम् अस्ति। नमस्कारः डॉक्टर पवारः। नमो नमः। अस्माकं वार्तावली कार्यक्रमे भवतः स्वागतम्। धन्यवादाः। सर्वप्रथमं तु मम मनसि एषा एव जिज्ञासा यत् दृष्टिबाधितः सन्नपि अध्ययन अध्यापनार्थं संस्कृतभाषायाः एव चयनं भवता किं विचारे कृतं? बाल्ये एव दृष्टिबाधा मम चिरसंगिनी जाता। एवं? तथापि तथापि बाल्ये यदा हिंदी गणितादि विषयाः मया अधीताः तदा गणितविषये मम प्रबला रुचिर्जाता। इदमपि मन्ये यत् संस्कृतभाषा शब्दान् श्रुत्वा मम मनसि कश्चन आह्लादो जायते स्म। परं संस्कृतमेव गृहीष्यामि इति मम मनसि निश्चिन्तता नासीत्। अग्रे दृष्टिबाधितक्षेत्रे गणितपठनपाठनविषयिणी बाधा आसीत्। तदा तस्मिन् समये संस्कृत गणितपठनस्य व्यवस्था नासीत्। तस्मात् मे सर्वा रुचिः संस्कृतं प्रति परावर्तिता। तदा संस्कृतभाषामेव स्वकीयं विषयं स्वीकृत्य मया अध्ययनाध्यापनाय निश्चितम्। अनेकैः पारिवारिकैः प्रतिबोधितः यत् कथं संस्कृतविषयः चीयते, वृत्तिर्न प्राप्स्यते। परं मया इदं चिन्तितं यत् संस्कृतमेव गृहीष्यामि, वृत्तिं लभे न वा लभे, परं संस्कृताध्ययनमेव करिष्ये। स्वीय अध्ययनकाले कीदृशं लिपिगतकाठिन्यम् अनुभूतं भवता? अपि च उच्चस्तरीयशिक्षायै ब्रेललिप्यां संस्कृतपाठ्यसामग्री सारल्येन उपलभ्यते न वा? वस्तुतः प्रश्नोऽयं विशेषः। यतोहि लिपिगतकाठिन्यं तु अद्यापि अनुभूयते। यतोहि ब्रेल माध्यमेन पुस्तकानि अद्यापि न प्राप्यन्ते। पूर्वापेक्षया तु प्राप्यन्ते, परं तथापि संस्कृत छात्राणां कृते बहु काठिन्यम् अद्यापि वर्तते। वस्तुतः यदा मम अध्ययनकालः आसीत् महाविद्यालये तदा स्वयमेव मया तत्र ब्रेलमुद्रणं मया पुस्तकानां कृतम्। अपि च तत्र एक परं महानुपकारः तत्रत्य आचार्यैः कृतः। तत्र ध्वनिमुद्रिकाणां बहुविषयाणां ध्वन्यङ्कनम् आचार्यैः कृतः। ध्वन्यङ्कनं कृतं। तेन ध्वन्यङ्कनेन न केवलं मदीयः अपि तु अनेकेषां दृष्टिबाधितछात्राणां महानुपकारो जातः। परम् अद्यापि यतोहि ब्रेलमाध्यमेन अध्ययनेन यः आनन्दः अनुभूयते तादृश आनन्दः तु केन अपि अन्येन माध्यमेन नानुभूयते। तद् ब्रेलमाध्यमेन संस्कृतसामग्री अद्यापि दुर्लभायते। तर्हि कथं सारल्येन प्राप्तुं शक्नोति? मया तत्र ध्वन्यङ्कनमाध्यमेन कदाचित् छात्राणां साहाय्येन, कदाचित् आचार्याणां साहाय्येन ध्वनिमुद्रणं क्रियते। अपि च तत्र स्वकीये सङ्गणके विविधानि पुस्तकानि स्थाप्यन्ते। अनेकानि पुस्तकानि मम
न केवलं मम सङ्गणके अपि तु दूरभाषेपि मया पुस्तकानि स्थापितानि। तेषाम् अध्ययनं मया स्वयमेव ब्रेल् लिप्यां ये गभीराः विषयाः भवन्ति तेषाम् अध्ययनं स्वयं ब्रेल् लिप्यामेव तेषां मुद्रणं विधाय मया क्रियते। संस्कृताध्ययनार्थं युवदर्शकेभ्यः भवतः कः परामर्शः? अहं ज्ञापयितुम् इच्छामि यत् संस्कृताध्ययनस्य अयं राजमार्गो वर्तते यूनां कृतेपि। यैः युवभिः संस्कृतं स्वीकृतं वस्तुतः सुरभारत्याः तेषाम् अस्मिन् क्षेत्रे वर्णनं कृतं। ते ससङ्कल्पः भवेयुः, कथम् आत्मविश्वासं दैवीसम्पदं च धारयेयुः, अपि च कदापि हीनभावनां न स्वीकुर्युः। वस्तुतः संस्कृतभाषा वर्तते भारतीयसंस्कृतेः आत्मा। तो आत्मक्षेत्रस्य अन्ये जनाः कीदृशमपि कार्यं कुर्वन्ति, बहूनि तत्र क्षेत्राणि वर्तन्ते, तद्विषये चिन्ता मा भूत्। भवान् तु संस्कृतभाषायां गीतकाव्यरचनामपि करोति। व्याकरणं नाम नीरसो विषयः स्वीक्रियते, तर्हि कथं भवतः प्रवृत्ति साहित्यसृजने जाता? सर्वप्रथमं तु अहम् इमां मान्यतां खण्डयितुम् इच्छामि यद् व्याकरणं नाम वर्तते नीरसो विषयः, लोके प्रथिता इयं मान्यता। परं वस्तुतः यदा व्याकरणं पठामः तदा वयम् अद्भुतं रसं कमपि अनुभवामः। वस्तुतः अपि च अस्माकं यः सूत्रकारः भगवान् पाणिनिरासीत् तेनापि आदौ व्याकरणं प्रोक्तं ततो जाम्बवती जयं। तर्हि यतोहि वयमपि रसादाने रसग्रहणे च स्वकीयम् अधिकारं मन्यामहे, तद्रीत्या साहित्यक्षेत्रेपि कश्चन प्रयासः, लघीयान् प्रयासः अस्माभिः कृतः। कविताः अपि निर्मीयन्ते। अत्र एकः विशेषः यत् प्रायशः संस्कृतभाषायां गभीरं साहित्यं लिख्यते इति जनाः मन्यन्ते। इमां मान्यतामेव स्वीकृत्य इमां मान्यताम् एव परिहर्तुं मया याः रचनाः संस्कृतमाध्यमेन कृताः ताः विनोदरचनाः वर्तन्ते, जनानां विनोदाय ते कल्पन्ते इति कृत्वा मनोविनोदविषये एव मया रचनाः कृताः। तर्हि श्रावयतु किमपि अस्माकं दर्शकेभ्यः। प्रायः दर्शकाः अनुभवितुम् इच्छन्ति। चायचषकं सर्वेषां लोकप्रियः विषयः भवति। तो चायचषकम् अधिकृत्य मया एका रचना कृता आसीत्। अहो बन्धवो लब्धव्यसनोऽस्मि जातः, कथयन्तु पार्श्वे भवेच्चेन्निदानं, प्रबुद्धे प्रभाते च शयनेऽपि रात्रौ लभे चायचषकं लभे चायपानम्। वाह, अति सुन्दरं। भवन्तोऽपि शृण्वन्तु दत्तावधानः, इमं चायपाने ममोत्कर्ष निकषं न यात्येव क्लान्तिर्लभेनैव शान्तिं न गृह्णामि यावज्ज्वलच्चायचषकम्। अहं चायपानं कदाचिच्च व्यसनं, सुखस्यैव मन्ये कदाचिन्निधानं, प्रबुद्धे प्रभाते च शयनेऽपि रात्रौ लभे चायचषकं लभे चायपानम्। लभे चायचषकं लभे चायपानं। बहु सुन्दरम्, अतिसुन्दरं। भूरिशः धन्यवादाः डॉक्टर पवारः। भवता सह साक्षात्कारस्तु नूनमेव अस्माकं दर्शकेभ्यः प्रेरणास्पदो सिद्ध्यति। दर्शकाः, काङ्क्षेऽहं यत् कदाचित् भवद्भिः सह लभे चायचषकं भवेत् चायपानम्। सञ्जय अलं चायपानेन स्वप्नरञ्जनेन च इह वार्तावल्यां वर्तसे। अत्र तावत् संस्कृतशिक्षणं प्रति अवधेयम्। भवतु भवतु, तत्रापि मधुरशब्दान् अवगच्छामि। नमस्कारः, स्वागतम् अत्र वार्तावल्याः संस्कृतशिक्षणक्रमे। आदौ पूर्वकक्षायाः पुनरावृत्तिः। मम नाम जीत्रां भट्टः, अहं शिक्षकः। भवतः नाम किं, भवान् कः? मम नाम शेखरः, अहं शिक्षकः। सम्यक्। अत्र पुस्तकं, तत्र चित्रं, तत्र किम् अस्ति? एतत् पुस्तकम् अस्ति। किम् अस्ति? अधुना पुस्तकम् अस्ति। एषः जितेन्द्रसिंहः अस्ति, एषा मञ्जु अस्ति।
एषा का अस्ति? एतत् व्यजनम् अस्ति। एतत् तत्र जवनिका अस्ति। तत्र का अस्ति? एषा शेखरः अस्ति। एषा का अस्ति? भवान् किं करोति? अहं शिक्षकः अस्मि। एषा शिक्षकः अस्ति। एषा का अस्ति? एषा का अस्ति? एषा गायिका अस्ति? एषा गायिका नास्ति। अधुना वा एषः प्रद्युम्न वा नास्ति। एषा कणिका वा नास्ति। एषा कणिका नास्ति। एषा मृत्युंजया वा आम एषा मृत्युंजयः। आम इति हाँ नास्ति नहीं नहीं है। भो दर्शका भवन्तः अपि वदन्तु अहं शिक्षकः वा? एतस्य नाम जितेन्द्रः। अस्याः स्त्रीलिङ्गे अस्य पुल्लिङ्गे। भवती उत्तिष्ठतु। अस्याः नाम कणिका। अस्य नाम जितेन्द्रः। कस्य नाम जितेन्द्रः? कस्याः नाम कणिका? कस्य नाम सूर्यप्रकाशः? तस्य नाम सूर्यप्रकाशः। यदा दूरे भवति तस्य नाम सूर्यप्रकाशः। भवान् आगच्छतु। अस्य नाम जितेन्द्रः। अस्य नाम जितेन्द्रः। तस्य नाम किं? तस्य नाम सूर्यप्रकाशः। तस्य नाम सूर्यप्रकाशः। अस्य नाम किं? अस्याः नाम कणिका। भवती उत्तिष्ठतु। तस्याः नाम पूजा। तस्याः नाम पूजा। अस्याः नाम तस्याः नाम किं? तस्याः नाम पूजा। कणिकायाः कङ्कणं। कणिकायाः कङ्कणं। कस्याः कङ्कणं? कणिकायाः कङ्कणं। कस्याः उपनेत्रं? पूजायाः उपनेत्रं। सूर्यप्रकाशस्य लेखनी। कस्य लेखनी? सूर्यप्रकाशस्य लेखनी। तिष्ठतु। स्त्रीलिङ्गे यः विसर्ग कणिकायाः। कणिकायाः स्त्रीलिङ्गे सूर्यप्रकाशस्य जितेन्द्रस्य स्यः का। हिंदी भाषायां का। जितेन्द्रस्य कणिकायाः सूर्यप्रकाशस्य पूजायाः। एवं मम लेखनी। कस्य लेखनी? मम नाम किं? भवत्याः नाम किं? भवतः नाम किं? भवतः नाम भवत्याः नाम मम नाम। मम पुस्तकं। कस्य पुस्तकं? अस्याः कण्ठहारः। अस्याः कण्ठहारः। यदा तत्र काठिन्यं भवति यदि चेत् रूप तत्र वादने रूपवचने तो तदा महोदयायाः महोदयस्य किं? महोदयस्य मंजू महोदयायाः कण्ठहारः। मंजू महोदयायाः कण्ठहारः। कस्याः कण्ठहारः? कस्य नासिका? कर्णः। कस्य कर्णः? केशः। कस्य केशः? केशः। कस्याः केशः? कणिकायाः केशः। वस्त्रं। कस्याः वस्त्रं? मुद्रिका। कस्याः मुद्रिका? बहु समीचीनं। स्त्रीलिङ्गे याः कणिकायाः, पुल्लिङ्गे स्य जितेन्द्रस्य। बहु समीचीनम्। अधुना एकः श्लोकः। वृक्षस्य हरितः वर्णः लताया हरितस्तथा पुष्पस्य पीतवर्णश्च रक्तवर्णः फलस्य च। वृक्षस्य कः वर्णः? हरितः वर्णः कस्य? लतायाः कः वर्णः? हरितः वर्णः कस्याः? कस्याः? लतायाः हरितः वर्णः। पुष्पस्य
पीतः वर्णः पुष्पस्य कस्य पीतः वर्णः फलस्य रक्तः वर्णः कस्य रक्तः वर्णः बहु समीचीनम् आगामि सप्ताहे पुनः मिलिष्यामः तावत् पर्यन्तं नमस्कारः धौतवस्त्रम् अस्ति संजय लेखनी अस्ति अरे अभिनय प्रिय संजय शृणु गीतानुवाद स्पर्धा विषये आकुलायते मनः निर्णयार्थमद्य मन तरपत हरिधर क्षण को आज मन तरपत हरिधर क्षण को आज मन तड़पत हरिदर्शन को आज इति गीतस्य संस्कृतानुवाद स्पर्धायाम् अद्य विजयी अस्ति मध्यप्रदेशे इंदौर नगरात् मनोहर जोशी। मनोहर महोदय बहुशः वर्धापनानि भवते। त्वदीयद्वारे स्थितोऽहं योगी त्वदीयद्वारे स्थितोऽहं योगी कदा भविष्यति तव मे दृष्टि शृणु मम भीतस्य मनसोनादं हरिदर्शनाय उद्वेजितं हृदयमध्य अब रोज दोपहर आपके लोकप्रिय कार्यक्रमों का नया गुलदस्ता। सिनेमा इस हफ्ते रंग तरंग, तेजस्विनी, डीडी न्यूज, केवल खबर पूरी खबर। दिल ढूंढता है फिर वही फुर्सत के रात दिन। अयि भो संजय किम् अन्विष्यति अत्र वार्तावल्याम्? नहीं नहीं इदं तु अस्मदीयम् अभिनवं स्पर्धागीतमस्ति। ओ एवं। दिल ढूंढता है फिर वही फुर्सत के रात दिन दिल ढूंढता है फिर वही फुर्सत के रात दिन बैठे रहे तसव्वुरे जाना किए हुए दिल ढूंढता है फिर वही फुर्सत के रात दिन दिल ढूंढता है फिर वही। मौसम इति चलचित्रस्य गीतमिदं भवद्भिः दर्शकैः गेयतानुकूल मौलिकानुवादपूर्वकं जुलाई मासे 18 दिनं यावत् अस्मभ्यं प्रेषणीयम्। निर्णयश्च ततोऽनन्तरं 23 दिनाङ्के घोषयिष्यते। सममेव स्नेहपूर्णपत्राण्यपि प्रतीक्षामहे वयम्। अंशु पटेरिया लिखति यत् कवितापूर्वकं सङ्गीतशिक्षणं यथा भ्रमरः गुञ्जति गुन्गुन्गुन् अतीव रुचिकरमस्ति। धन्यवादः। लोकेभ्यः सारल्येन संस्कृतशिक्षणाय भवदीयः प्रयासः एषः अग्रेपि प्रवर्तिष्यते इति आशासे। धन्यवादः। दर्शकाः संस्कृतशिक्षणम् अधिकृत्य अस्माभिः बहूनि पत्राण्यपि प्राप्तानि। तेषु मृत्युञ्जय प्रताप सिंह, अंशुल पटेरिया, आरव पटेरिया,
आकांक्षा सिंह, कुशलदीप सिंह, सौम्या च अन्यतमाः सन्ति। वार्तावल्याः वार्षिक अङ्कविषये लिखन्ति सौम्या सूचयति यत् अयम् अङ्कः उत्तमगीतसाक्षात्कारसमलङ्कृतः, प्रभावी संस्कृतशिक्षणसमन्वितः, भव्यसंयोजनसज्जितः च आसीत्। सौम्या महाभागे वार्तावलीगणः कृतज्ञोऽस्ति। दर्शकाः सम्प्रति च सम्प्राप्ताः वयं वार्तावल्याः अद्यतनाङ्कस्य अन्तिमपदक्रमं प्रति। अनुज्ञापयन्तु अस्मान्, तिष्ठन्तु च भवन्तः सर्वे स्वस्थाः, मुदिताः, सन्तुष्टाश्चापि। पुनर्मिलामः, शं च भूयात् इति कामये। नमो नमः। ऋते गुरुं ज्ञानं कुतो लप्स्येऽहम्। ऋते गुरुं ज्ञानं कुतो लप्स्येऽहम्। देहि दानं हरेर्गुणान् गातुं, सद्गुणान् संसेतुं त्वम् आधारः। हरिदर्शनाय उद्वेजितं हृदयमध्य। मुरळिमनोहर कुरुन निराशम्, ओ दुःखहासिन जहि सहवासम्। मुरळिमनोहर कुरुन निराशम्, ओ दुःखहासिन जहि सहवासम्। मे दर्शन भिक्षां दे